श्रीलक्ष्मीसहस्रे मङ्गलस्तबकः सप्तमः भागधेयं भजेयं सति फणिशैलकुटुम्बिनः मनीषिणो यदेवाहुः मङ्गलानां च मङ्गलम् भागधेयं भजेयं सति फणिशैलकुटुम्बिनः मनीषिणो यदेवाहुः मङ्गलानां च मङ्गलम् तनोति सिन्धो तनये कथञ्चित् तवांशलेशो यदि सन्निधानम् त्रिनेति माङ्गल्यम् उदेत्यखर्वम् दूर्वादिरेवात्र निदर्शनम् गरुडध्वज वल्लभे शुभे गणवर्णादिज दोषशान्तये वरदे तव वाचकं पदम् कवयः काव्य मुखे प्रयुञ्जते विदुः पदाब्जम् अवरिष्वमङ्गलम् हरिप्रिये यत्परिचार वैभवाति समाश्रिता थानुमपि श्मशानगम् जगत्यपर्णा अजनि सर्वमङ्गला पातो दुग्धपयोनिधिः सह भुवत् एकौ शुभाद्याशुभाः देवत्वं व्यय दिव्यमङ्गलवपुः श्रीवत्स लक्ष्मापतिः नाम श्रीविति धाम पद्मम् अखिलक्षेमङ्करः पक्षिराति स्वाह को हरिवल्लभे कवयितुं माङ्गल्यमीष्टे तव यस्तु श्रीर्नपुरस्करोति अविनयति वस्तु त्वदीयं शुभम् तस्मिन्नृत्यति दुर्गतिश्चिरतरम् तत्र प्रमाणं पुनः दुर्वासः प्रतिघोद्यमाति
अधिगत स्वर्वत्वच्युतिः दिव्यं बाल्यमहो मदागणयन्ते देवः शचीवल्लभः शिवोदयकरी करुणाभिरार्द्रा युक्तं सवाम्ब भजते भवतारकत्वम् ज्येष्ठाश्रयोऽपि मघवान् स्तुतिभिस्तवाहो प्राप्यातुलोचमि पुनर्वसुवर्गमुच्चम् फणिषयदयिते तव स्तुतिः भगवति पावन रीतिमाश्रिता वितथमत एव तद्बलाति शुभमगतोऽपि सुमङ्गलत्यहो त्वद्भ्रातुरिन्द्रोः अनुचारयोगाति प्रायेण मूढोऽपि अशुभः कुजन्मा स भूविभूषे समुधाग्रगण्यः बभूव जग्राह च मङ्गलाख्याम् दगृहे क्वचिति अच्युतोऽवतारे जगतां मातरि नाहं वयं पुरायः जगतां मातरि नाहं वयं पुरायः तमजस्रम् इदां वयं नयन्ति शिवतातं स्तातिम् आतनोषि कुरुत्पत्तिमूलमपि केशवपादपद्मम् कल्याणि ते शुभकराम्बुज मेलनेन त्रैलोक्यमङ्गलम् अजीजनति अद्धिगन्ये तीर्थं शिवत्वपरिदायि कपालिनोऽपि कन्ये दुग्धोदन्वत पावकीनम् मन्ये रूपं मङ्गलं मङ्गलानां यत्सावरण्य प्राप्तभद्रा हरिद्रा सौमङ्गल्यं संविधत्ते वधूनां यष्टे रूपमुपास्ते
శుభం ప్రపన్నం శ్రియం హరిద్రాజాం తత్ర తు నయేన సవహేతి అవత్ర జనని శ్రియం హరిద్రాజాం యస్తే రూపముపాస్తే శుభం ప్రపన్నం శ్రియం హరిద్రాజాం తత్ర తు నయేన సవహేతి అముత్ర జనని శ్రియం హరిద్రాజాం ఇది ఆప్యయ శ్రీ వెంకటార్య దీక్షితస్య కృతి ఖలు లక్ష్మీ సహస్రే మంగళస్తబక సప్తమః సంపూర్ణః.